ॐ oh. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्दये शान्धाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ॐ o... विश्वं विष्णोर्भषत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भुदा भूतात्मा भुदा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदा नेता प्रधानपुरुषेश्वरः नारसिंहवपुर् श्रीमान् सर्वशर्वशिवस्थाणुर्भूदादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः विश्वकर्मा मनुस्त्वष्टास्तविष्टस्तविरोध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्षप्रदर्धनः प्रभूदस्त्रिकुब्धामपवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठ श्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वि मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शकृतज्ञकृतिरात्मवान् सुरेशरणं शर्म प्रजाभवः अहः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः

अमृतशाश्वदस्तानुर्वरारोहो महातपः सर्वगस्सर्वविद्भानुविश्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्षकृधाकृदः चतुरात्मा चतुर्व्यूहचतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्त सहिष्णुर्जगदादिजः अनघो विजयो जेदविश्वयोनिर्पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुजिरूर्जितः अतीन्द्रः संग्रहः सर्गो धृधात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाभरः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्विधिः अनिर्दिश्य वपुर् श्रीमानमेयात्मा महादृदृग् महेश्वासो महीभर्ता श्रीनिवासतां गदिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बदिः मजिजिद्दमनोऽ भुजगोत्तमः हिरण्यनाभस्तुत पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहसन्धादा सन्धिमान् स्थिरः अजो दुर्मर्शनशास्त्रविश्रुतात्मा सुरारिहा सुरारि गुरुर्गुरुदमो धाम सत्यसत्यपराक्रमः निमिषो निमिष अग्रणिर्ग्रामणे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्त गोभक्तिरनिलो धरणीधरः सुप्रसादप्रसन्नात्मविश्वदृग्विश्वभुक्विभुः सत्कर्ता सत्कृदस्साधुर्जघ्नुर्नारायणो नरः असङ्ख्ययो प्रमेयात्मा विशिष्टशिष्टकृत्सुचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाही वृषभो विष्णोर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपा शिविविष्टप्रकाशनः ओजस्तेजोद्विधिधरा प्रकाशात्मा प्रतापनः हृद्धस्पष्टाक्षरो मन्द्रश्चन्द्रां शुर्भास्करद्विधिः आमृतांशोद्भवो भानुशस्य बिन्दुस्सुरेश्वरः औषधं जगद सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नलः कामः कामघृत्कान्धः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तु नैगमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजिद इष्टो विशिष्टशिष्टेष्टा शिखण्डीनहुशो वृषः क्रोधः क्रोधघृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदिदप्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तप्रदिष्ठिदः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्वानुरादिदेव पुरन्दरः अशोकस्तारनस्तारशूरशौरीर्जनेश्वरः अनुकूलसदावर्तपत्नीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षपद्मगर्भशरीरभृद् महर्धिर्दवृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हे दुर्धामोदरः महीधरो महाभागो वेगवानमिताशनः उल्भवक्षोभणो देव श्रीगर्भपरमेश्वरः

प्राणद प्राणदप्रणवपृदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋदुसुदर्शनकालपरमेष्टि परिग्रहः उग्रस्संवसरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुर्प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तविष्टोभुर्धर्मयुगो महामघः नक्षत्रनेमिर्नक्षत्रिक्षमक्षामसमीहनः यज्ञ इज्यो महेज्यश्च क्रदुर्सत्रं सतां गदिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृद सुमुखसूक्ष्म सुघोष सुगद सुहृद मनोहरोजिदक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापि नैकात्मा नैकर्म नाएका कृत वल्सरो वल्स रत्नगर्भो धनेश्वरः धर्मगुद्धर्म कृद्धर्मि सदसक्षरमक्षरम् अभिज्ञाता सहंसांशुर्विधादा कृतलक्षणः गभस्तनेमि सत्वस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोगोपधिर्गोप्तज्ञानगम्यपुराधनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतवस्सोमपुरुजित्पुरुसप्तमः विनयोजयः सत्यसन्धो दार्हा सात्त्व दाम्पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिरनन्दात्मा महो दधिशयोऽन्धः अजो महार्हस्वभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपदिः त्रिपद त्रिदशाध्यक्ष महाशृङ्गकृतान्धकृत महाबराहु गोविन्द सुषेणकनकाङ्गी गुह्यो गभीरगहनो गुप्तचक्रगदाधरः वेधास्वाङ्गो जिदकृष्णो दृढसङ्घर्षणोच्युदः वरुणो वारुणो वृक्षपुष्कराक्षो महामनः भगवान् भग हानन्दिवनमालीहलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गदि सप्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः ्यासकृच्छमशान्दो निष्ठा शान्तिपरायणः शुभाङ्गशान्तिदसृष्ट कुमुद कुवलेशयः गोहिदो गोपधिर्गोप्तवृषभाक्षो वृषप्रियः अनिर्वृत्तिनिवृत्तात्मा संक्षेत्मा क्षेम श्रीवल्सभक्षा श्रीवासा श्रीपति श्रीमदाम्बरः श्रीधर श्रीनिवास श्रीनिधिर् श्रीविभावनः श्रीधर श्रीधर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वङ्गशदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजिदात्मविधेयात्मसत्कीर्तिचिन्नसंशयः उदीर्णः सर्वदचक्षुरनीशशाश्वतस्थिरः भूषयो भूषणो भूधिर्विशोकशोकनाशनः अर्चिष्मानर्चिदकुम्भविशुद्धात्मा विशोधनः अनिरुद्धो प्रतिुम्नोमिद विक्रमः कालनेमिनिशूरजनीश्वरः त्रिलोके त्रिलोकात्मा त्रिलोकेश केशवाक्येशिहा -के हरिः कामदेवः कामपाल कामीकान्दकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्राह्मणो ब्रह्मि ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामघोरगः महाक्रदुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिसोदारणप्रियः पूर्णः पुण्यपुण्यकीर्तिरनामयः मनो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिसत्परायणः शूरसेनो यदुश्रेष्ठसन्निवासा सुयामुनः भूदावासो वासुदेवा सर्वासुनिलयोनलह, नलः दर्पः दर्पदो दृप्तो दुर्धरोधापराजिदः विश्वमूर्तिर्महामूर्तिरमूर्तिमान् अनेकूर्तिरव्यक्तः शतमूर्तिको नैकसम्पदनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वाराङ्गचन्दनङ्गीरहामिषमशून्यो मृदासीरजलश्चलः मानीमानदोमान्यो लोक स्वामी त्रिलोकदृग सुमेधा मेधजो धन्यसत्यमेधाधराधरः तेजोवृषोद्युदितरा सर्वशस्त्रभृदाम्बरः प्रग्रहो न्यग्रहो व्यग्रो नैकशृङ्गो गदाग्रजह चतुर्मूर्तश्चर्बाहु चतुर्भ्यूह चतुर्गदिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपाद समाभर्तो निवृत्तात्मा दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुन्दुस्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उल्भव सुन्दर सुन्दो रत्ननाभुलो अर्को वाजस न सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरीश्वरः महाकृतो महागर्तो महाभूतो महानिधिः कुन्द पर्जन्यपावनोऽनिलः अमृतांसोऽ सर्वतोमुखः सुलभ सुवृदसिद्धत्रुचिच्छत्रुतापनः न्यग्रदो दुम्बरोद्धचाणूरान्ध्रनिषूदनः सहस्रार्चि सप्त जि सप्तैदसप्तमाहनः अमूर्तीरन गोचिन्द्यो भयकृयनाशनः अनुबृहत्कृश स्थूलो बुन निर्गुणो महान् अधृत स्वधृतस्वास्य प्राङ्गो वर्धनः भारभृत्कदितो योगि योगी, योगी सर्वकामदः आश्रमश्रमण सुवर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डो दमैदापराजितः सर्वसहो नियन्तानि नियमो यमः सत्त्ववान् सात्विगः सत्यसत्यधर्मपरायणः अभिप्रायप्रियार्होहात्प्रीतिवर्धनः विहाय स गदर्ज्योदर्सुजु हुदभुग्भुः दुग दुग रविर्विरोजनः सूर्यसवितारविलोचनः अनन्दो हुद भुग्भोक्ता सुगदो नैकचोग्रजः अनिर्भिण्ण सदा मर्षि लोकाधिष्ठानमद्भुदः सनासनातनतमः कपिलकपिरव्ययः स्वस्ति धः स्वस्ति हृस्वस्ति स्वस्ति भुक्स्वस्ति दक्षिणः हरौद्र चक्री विक्रमीर्जितशासनः शब्दाधिकशब्दशः शिशिरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीदभया पुण्यश्रवणकीर्तनः ക്ഷണസ് അനന്തോ നന്ദശ്രീജിതമന്യുഭയാ ചതുരശ്രോകീരാത്മവിദിശോ വ്യതിശോദിശ അനദിർഭൂഭൃഗു വോ ലക്ഷ്മി സു വീരോരുചിരംഗദ ജനനോ ജന ജന്മാർമോ ഭീമ പരാ प्राणद ऊर्ध्वकसत्पदाचारप्राणदप्रणवपणः प्रमाणं प्राणनिलया प्राणप्राणजीवनः तत्त्वं तत्त्वविदेकात्मजन्ममृत्युजरादिकः

सर्वप्रहरणायुध सर्वप्रहरणायुध ॐ नम इति नमस्त्वनन्दाय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः वनमाली गदी वनमालि गदिशागी शङ्घी चक्रीजनन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विष्णुर्वासुदेवोभिरक्षतु वनमाली गदी गदिशागी शङ्घी चक्रीजनन्दकी श्रीमन्नारायणो विष्णुवासुदेवोभिरक्षतु वनमालि गदि शार्गी शङ्घी चक्री जनन्दकी श्रीमन्नारायणो विष्णुवासुदेवोऽक्षतु कायेन वाचा मनसेन्द्रिये वा बुद्ध्यात्मना वा प्रकृते स्वभा करोमि यद् सकलं परस्मै नारायणायेति समर्पयामि सर्वं नारायणायेति समर्पयामि